पूर्वतनपाठेषु वयं स्वरसन्धिविषये व्यञ्जनसन्धिविषये च पठितवन्तः स्मः। इदानीं वयं विसर्गसन्धिं पठिष्यामः। यथा वयं पूर्वं जानीमः एव, स्वराणां मध्ये यदा सन्धिः भवति, वर्णपरिवर्तनं भवति, तदा स्वरसन्धिः उच्यते। एवमेव व्यञ्जनवर्णानां यदा स्वरवर्णेन अथवा व्यञ्जनवर्णेन संयोगः भवति, तदा व्यञ्जनसन्धिः उच्यते। तथैव विसर्गसन्धिः यदा विसर्गस्य अनन्तरं विसर्गेण सह स्वरस्य अथवा व्यञ्जनवर्णस्य संयोगः यदा भवति, तदा विसर्गस्य स्थाने किञ्चन परिवर्तनं भवति, तदा सः सन्धिः विसर्गसन्धिः उच्यते। विसर्गस्य स्थाने चतुर्धा परिवर्तनं भवति। यथा अत्र दृश्यते, विसर्गस्य स्थाने उकारः भवति, विसर्गस्य स्थाने रेफः भवति, विसर्गस्य स्थाने सकारः भवति, अथवा विसर्गस्य स्थाने लोपः भवति। किमपि न भवति, यथास्थितिः भवति। विसर्गस्य लोपः भवति, तस्य स्थाने अन्य कोऽपि वर्णः न भवति इति तात्पर्यम्। अत्र वयम् अवगच्छामः, यथा पूर्ववर्णः परवर्णः तत्र पुनः परिवर्तनम् इति वयम् अत्र अवगच्छामः। यदि पूर्ववर्णे विसर्गः अस्ति, तदनन्तरं परवर्णे यदि अकारः अस्ति अथवा मृदुव्यञ्जनम् अस्ति, मृदुव्यञ्जनं वयं पूर्वं ज्ञातवन्तः। प्रथमं वर्गीयव्यञ्जनस्य प्रथमं द्वितीयं विहाय, प्रथमं द्वितीयं स श स इति विहाय अन्य तृतीयवर्णः, चतुर्थवर्णः, पञ्चमवर्णः य र ल व ह, एते सर्वे मृदुव्यञ्जनानि सन्ति। तर्हि अत्र इदानीं विसर्गस्य अनन्तरं यदि ह्रस्वकारः अथवा मृदुव्यञ्जनम् अस्ति, तर्हि विसर्गस्य स्थाने उकारः भवति। विसर्गसन्धौ कश्चन विशेषः अस्ति। विसर्गः भवति, विसर्गतः पूर्ववर्णस्य विषये अनन्तरवर्णस्य विषये च चिन्तनं करणीयं। यथा अत्र विसर्गः अस्ति, विसर्गतः पूर्वं ह्रस्व अकारः आवश्यकः, तदनन्तरम् अकारः ह्रस्व अकारः, अनन्तरम् अथवा मृदुव्यञ्जनं। मृदुव्यञ्जनम् इत्युक्ते वयं जानीमः, वर्गीयव्यञ्जनस्य प्रथमं द्वितीयं स श स इत्येतानि अक्षराणि विहाय तृतीयवर्णः, चतुर्थवर्णः, पञ्चमवर्णः य र ल व ह इत्येतानि मृदुव्यञ्जनानि सन्ति। अतः विसर्गतः पूर्वं यदि ह्रस्वकारः, विसर्गस्य अनन्तरं ह्रस्वकारः अथवा मृदुव्यञ्जनम् आगच्छति, तर्हि विसर्गस्य स्थाने उकारः भवति। यथा रामः अपि, अत्र विसर्गः अस्ति रामः इत्यत्र, विसर्गतः पूर्वं ह्रस्वकारः अस्ति, तदनन्तरं ह्रस्वकारः अस्ति, अतः अत्र विसर्गस्य स्थाने उकारः भवति। अत्र यदा उकारः भवति, तदा एवं स्थितिः भवति, राम उ इति स्थितिः भवति। तदा राम उ इत्यत्र अत्र अकारः, तदनन्तरम् उकारः, तदा गुणः इति भवति। विसर्गसन्धौ वयं पठितवन्तः, अकारस्य अनन्तरं यदि इक् भवति, इ उ ऋ लृ इत्येते वर्णाः यदि आगच्छन्ति, तर्हि गुणः भवति। अतः तदा गुणः भवति, रामो इति स्थितिः भवति। तदा रामो अपि एवं स्थितिः भवति। इदानीम् अत्र
रामो इति ओकारः अस्ति अन्ते, अपि च एतत् पदस्य अन्ते अस्ति, इत्युक्ते संस्कृतशब्दस्य अन्ते ओकारः अस्ति। यदि पदस्य अन्ते पदान्तः ओकारः भवति अथवा एकारः भवति तर्हि पूर्वरूपसन्धिः भवति। तदा अत्र अनन्तररूपं यदस्ति तद् न भवति। तदा रामोऽपि इति लिख्यते। अत्र वयं पूर्वरूपसन्धिं बोधयितुम् अत्र अवग्रहचिह्नं लिखामः। एतस्य अवग्रहचिह्नस्य उच्चारणं न क्रियते, अतः रामोऽपि। अतः एतादृशप्रसङ्गे आरम्भे उकारः भवति, उकारस्य अनन्तरं गुणः भवति। अत्र यदा गुणः भवति तदनन्तरं पुनः पूर्वरूप भूत्वा अत्र रामोऽपि इति अत्र एषा स्थितिः भवति। विसर्गसन्धिप्रकरणे इदानीम् अत्र उकारः गुणः पूर्वरूपसन्धि इति भवति। तथा अत्र इदानीं द्वितीयम् उदाहरणम् अस्ति बालः। अत्र विसर्गः अस्ति, विसर्गस्य अनन्तरं धावति इत्यत्र धकारः यः अस्ति एतत् मृदुव्यञ्जनम् अस्ति, चतुर्थवर्णः अस्ति वर्गीयव्यञ्जनस्य। अतः अत्र विसर्गस्य स्थाने उकारः भवति। अत्रापि स्थितिः एवं भवति बाल उ इति। अत्र इदानीं लकारस्थः अकारः उकारः इति द्वयोः मेलनेन ओकारः इति गुणसन्धिः अपि भवति। अतः बालो धावति इति एवं रूपं भवति। इदानीं वयं पुस्तकस्थानि उदाहरणानि पठामः, अपि च एतत् विसर्गसन्धिम् अवगच्छामः। प्रथमं नियमं यद् वयं ज्ञातवन्तः, विसर्गस्य स्थाने उकारः भवति, तत्सम्बन्धिनी उदाहरणानि सन्ति। अद्य रामोऽपि आगतवान्, रामः अपि। अत्र विसर्गस्य अनन्तरं ह्रस्व अकारः अस्ति, अतः अत्र विसर्गस्य स्थाने उकारः भवति, अनन्तरं गुणसन्धिः भवति रामोऽपि। वत्स बालोऽसि त्वम्। अत्र बालः असि, बालोऽसि। अत्र विसर्गस्य स्थाने उकारः भवति, अनन्तरं गुणः अपि भवति, अतः बालोऽसि इति अस्ति। देवोऽवतु सर्वान्। देवः अवतु सर्वान् इति अर्थः। अवतु इत्युक्ते रक्षतु। देवः विसर्गस्य स्थाने उकारः भवति, तदनन्तरं गुणसन्धिः भवति। धनिकः अगच्छत्, धनिको गच्छत् स्वग्रामम्। धनिको गच्छत्, धनिकः अत्र विसर्गस्य स्थाने उकारः, तदनन्तरं पुनः गुणः भूत्वा धनिको गच्छत् इति भवति। जनैः धर्मोपाल्यत। धर्मः अपाल्यत, धर्मोपाल्यत। अत्र विसर्गस्य स्थाने उकारः, अनन्तरं गुणः जातः अस्ति। बालो धावति वेगेन। अत्र वयं पूर्वमेव एतद् दृष्टवन्तः, विसर्गस्य स्थाने उकारः भवति, अनन्तरं गुणः भवति। बालः धावति, बालो धावति। सेवको वस्तूनि आनयत्। सेवकः वस्तूनि। अत्र विसर्गस्य अनन्तरं मृदुव्यञ्जनम् अस्ति वकारः इति, अतः अत्र विसर्गस्य स्थाने उकारः जातः अस्ति, तदनन्तरं गुणः जातः अस्ति। सेवको वस्तूनि आनयत्। अध्यापको गीतं पाठयति। अध्यापकः गीतं पाठयति। अत्र विसर्गस्य स्थाने उकारः जातः, अनन्तरं गुणः जातः। किमर्थम् इत्युक्ते अग्रे गकारः इति मृदुव्यञ्जनम् अस्ति। अद्य अष्टमो दिनाङ्कः। अष्टमः दिनाङ्कः, अष्टमो दिनाङ्कः। अत्रापि मृदुव्यञ्जनम् अस्ति विसर्गस्य अनन्तरम् इति कारणेन विसर्गस्य उकारः जातः, अनन्तरं गुणः अपि जातः। विसर्गस्य अकारो भवति। विसर्गस्य अकारः भवति। अत्र
विसर्गस्य अनन्तरं मृदुव्यञ्जनं भकारः अस्ति इति कारणेन विसर्गस्य उकारः भवति, अनन्तरं गुणः भवति। एवमेव अन्यानि उदाहरणानि सन्ति। सेवको वस्तुनि, सेवकः वस्तुनि, अध्यापको गीतम्, अध्यापकः गीतम्, अष्टमः दिनाङ्कः, अष्टमो दिनाङ्कः। अत्र सर्वत्रापि आरम्भे उकारः भवति, अनन्तरं गुणः भवति इति कारणेन एवं रूपाणि भवन्ति। तथा अत्र अन्यानि उदाहरणानि अपि सन्ति। आरम्भे सन्धिविच्छेदः अस्ति, अनन्तरं सन्धिकृतः अस्ति। मोक्षः अस्ति, मोक्षोऽस्ति। अत्र विसर्गस्य अनन्तरम् अकारः अस्ति, अतः उकारः गुणः च जातः। युयुधानः विराटः, युयुधानो विराटः। अत्र विसर्गस्य अनन्तरं मृदुव्यञ्जनम् अस्ति, अतः उकारः गुणः च जातः। तुमुलः अभवत्, तुमुलो भवत्। अत्र विसर्गस्य अनन्तरं ह्रस्व अकारः अस्ति, अतः उकारः गुणः च जातः। कुन्तिपुत्रः युधिष्ठिरः, कुन्तिपुत्रो युधिष्ठिरः। अत्र विसर्गस्य अनन्तरं उकारः, अनन्तरं गुणः जातः, यतः यकारः इति मृदुव्यञ्जनम् अस्ति। धृष्टद्युम्नः विराटः। अत्रापि विसर्गस्य अनन्तरम् उकारः गुणः च जातः, यतः वकारः इति मृदुव्यञ्जनम् अस्ति। द्रुपदः द्रौपदेयाः, द्रुपदो द्रौपदेयाः। अत्र विसर्गस्य अनन्तरम् उकारः गुणः च जातः, यतः द इति मृदुव्यञ्जनम् अस्ति। तथैव घोषः धार्तराष्ट्राणां, घोषो धार्तराष्ट्राणाम्। अत्रापि विसर्गस्य अनन्तरम् उकारः गुणः च जातः, यतः धकारः मृदुव्यञ्जनम् अस्ति। हृषिकेशः देवदत्तं, हृषिकेशो देवदत्तम्। अत्रापि विसर्गस्य अनन्तरं मृदुव्यञ्जनं दकारः इति अस्ति इति कारणेन विसर्गस्य स्थाने उकारः, अनन्तरं गुणः जातः, हृषिकेशो देवदत्तम्। अभ्यासः दत्तः अस्ति। प्रथमे अभ्यासे अस्माभिः सन्धिः करणीयः अस्ति। देवः अस्ति, देवोऽस्ति। यतः अत्र विसर्गस्य अनन्तरम् अकारः अस्ति, यदि विसर्गस्य अनन्तरं ह्रस्वकारः भवति तर्हि विसर्गस्य स्थाने उकारः भवति। पुनः उकारस्य अनन्तरं वयं गुणसन्धिं करिष्यामः, तदा देवोऽस्ति इति लिखामः। ओकारस्य अनन्तरम् अवग्रहचिह्नम् अपि लिखामः। एवमेव वयम् अत्र विद्यमानाः ये अभ्यासाः सन्ति तेषां सर्वेषामपि वयं सन्धिं कृत्वा उत्तरमालातः मेलयित्वा वयं स्वस्य उत्तरस्य परिशीलनम् अपि कर्तुं शक्नुमः। द्वितीय उदाहरणमस्ति। अत्र एवमस्ति, रामोपि उदाहरण का अनुसरण करते हुए तीनों संधियों उकारः, गुणः तथा पूर्व रूप को स्पष्ट कीजिए। अत्र गजोस्ति इति अस्ति, गजः अस्ति। अत्र विसर्गस्य अनन्तरं ह्रस्व अकारः अस्ति, अतः विसर्गस्य स्थाने उकारः जातः, गज उ अस्ति। अनन्तरम् अत्र गज इत्यत्र यः अकारः, अनन्तरं यः उकारः, तत्र गुणः भवति। अतः अ उ इति तस्य गुण एकादेशः भवति, तदा गजो अस्ति इति रूपं भवति। यदा पदान्त एङ् इत्युक्ते यदि पदस्य अन्ते, संस्कृतशब्दस्य अन्ते एकारः अथवा ओकारः यदि भवति, तदनन्तरं यदि ह्रस्व अकारः भवति तर्हि पूर्वरूपसन्धिः भवति इति वयं पूर्वं पठितवन्तः स्वरसन्धिसन्दर्भे। अतः अत्र पूर्वरूपं भवति, अनन्तरं गजोस्ति। यदा पूर्वरूपं भवति तदा वयम् अवग्रहचिह्नं लिखामः।
एवमेव देवो अवतु इति अस्ति। देवः अवतु, आरम्भे देव उकारः अवतु इति कुर्मः, तदा अ उ इति गुणः भवति देवो, अनन्तरं देवो अवतु, तदा पुनः पदान्त ओकारः अस्ति, अनन्तरं ह्रस्वकारः अस्ति इति कारणेन पूर्वरूपसन्धिः भवति। अतः उकारः गुणः अनन्तरं पूर्वरूप इति। अत्र यदा विसर्गसन्धौ उकारः भवति तदा अंशत्रयं भवति। अन्येषु सर्वेषु उदाहरणेषु वयम् एवमेव अभ्यासं कृत्वा उत्तरमालातः पुनः स्वकीय लिखितस्य उत्तरस्य पुनः परिशीलनं कर्तुं शक्नुमः।